व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकऋचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभृत्प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। एतस्मिन् पटले संस्कृत शौर्यम् इत्याख्ये सम्बद्धाः समेऽपि विद्वांसः सर्वे जिज्ञासवः छात्राः सहृदयाः शास्त्ररसिकाः सज्जनाः अथ च संस्कृत शौर्यम् इत्याख्यस्य पटलस्य संस्थापकः संचालकः डॉक्टर राजकुमारः समेषाम् एतस्मिन् महाभाष्य व्याख्याने स्वागतं वर्तते। ह्यस्तने तावत् विचारितमासीत् यत् व्याकरणशास्त्रस्य प्रतिपादनं कया रीत्या कुर्यात्। तत्र प्रतिपदपाठः तर्कसङ्गतः नास्ति, यतो हि बृहस्पतिः इन्द्रं दिव्यवर्षसहस्रं यावत् शब्दपारायणं प्रोवाच, किन्तु पारं न गतवान्। तत्र अध्ययनकालः दिव्यं वर्षसहस्रम् आसीत्। अधुना तु अधिकतमः अध्ययनकालः तत्र 18 वर्षात्मकः, यतो हि 25 वर्षीयः यावत् न भवति अध्येता तावदेव प्रायः पठति इति कृत्वा 5 वर्षात् अध्ययनकालं चेन्मन्यते तर्हि 20 वर्षाणि एव भवन्ति। अस्माद्धेतोः अल्पीयसि काले शब्दपारायणस्य ग्रन्थस्य या शब्दपारायणस्य प्रतिपदपाठस्य सम्यक्तया अध्ययनं न कश्चन कर्तुमर्हति इति कृत्वा तत्र कश्चन अन्यः प्रयत्नः विधेयः, यत्र समेषां ज्ञानं सम्यक्तया शब्दानां स्यात्। तत्रुक्तमासीत् यत् विद्या चतुर्भिः प्रकारैः उपयोगिनी भवति। आगमकालेन, स्वाध्यायकालेन, प्रवचनकालेन, व्यवहारकालेन। एतस्य व्याख्या यद्यपि ह्यस्तने कृतासीत्, किन्तु अधुनापि किञ्चित् उच्यते। यतो हि आगमकालः इत्यस्य अर्थः भवति ग्रहणकालः। गुरोः समीपे गत्वा विद्यार्थी, छात्रः, शिष्यो वा नियमेन विद्यां स्वीकरोति। नियमानाम तत्र उपनयनानन्तरं ब्रह्मचर्यव्रतं धृत्वा अनन्तरं तत्र ये नियमाः स्मृतिषु कथिताः सन्ति ब्रह्मचारिणः, तान् नियमान् पालयन् गुरोः सेवां रतः तत्र गुरुकृपया गुरोः विद्यां गृह्णाति इति कश्चन नियमः। अतएव लिखितं वर्तते गुरुशुश्रूषया विद्या। विद्यायाः सम्यक् प्राप्तिः गुरुसेवया एव भवति। अतएव यद्यपि अन्येपि तत्र विद्याप्राप्तये उपायाः सन्ति, गुरुशुश्रूषया विद्या पुष्कलेन धनेन वा
अथवा विद्यया विद्या चतुर्थोरैव कश्चन इति कश्चन नियमः प्रोक्तः वर्तते। तत्र मुख्यः नियमः विद्याप्राप्तये गुरुशुश्रूषा एव। गुरुप्रसन्नः सन् शिष्याय स्वकृपया सर्वं ददाति। धनदानेन विद्यायाः प्राप्तिः तत्र सम्यक्तया न भवितुम् अर्हति। यावत् धनं दीयते तावत् विद्या प्रदीयते। विद्यया विद्या इत्यत्र यावत् कश्चन विद्वान् कमपि विद्वांसं यत्किमपि शास्त्रं विद्यां वा वदति तावदेव अपरोपि तं प्रतिवदति। अत्र विनिमयः भवति, व्यापारः भवति कश्चन। तत्र पुष्कलेन धनेन इत्यत्रापि अथ च तत्र विद्या विद्या इत्यत्रापि। किन्तु गुरुशुश्रूषया या विद्या प्राप्यते तस्यां विद्यायां गुरुकृपा तत्र संपृक्ता भवति। तस्माद्धेतोः सा विद्या फलवती भवति। अतएव गुरुशुश्रूषया विद्या इत्यस्य मुख्यं तात्पर्यम् आगच्छति। तत्र अध्ययन प्रणाली का स्यात् तस्मिन् विषये कथ्यते यत् गुरोरुच्चारणानुच्चारणपूर्वकम् अध्ययनं स्यात्। यतोहि पूर्वं शब्दानां सम्यक् तया उच्चारणम् आवश्यकं भवति। अनन्तरं तेषां शब्दानां यत् तात्पर्यम् अर्थः विशिष्ट विचारो वा सोऽपि गृह्णीयो भवति। अतएव अत्र आगमकालः अर्थात् यया रीत्या विद्यायाः आगमः सम्यक्तया शिष्येषु भवेत् तादृशः सर्वोऽपि प्रयत्नः क्रियते। अतएव आगमकाले अनन्तरं स्वाध्यायकाले स्वाध्यायो नाम पुनर्तस्यावलोकनम् उच्चारणम् अर्थानुसन्धानम् किमपि विशिष्टचिन्तनम् एवं तत्र स्वाध्यायस्वरूपं भवति। तो स्वाध्यायकालेन तत्र विद्यायाः उपयोगिता भवति। अनन्तरं प्रवचनकाले प्रवचनस्वरूपमपि द्विविधं भवति। एकं प्रवचनं भवति ये अस्माकं सहपाठिनः सन्ति तेषां समक्षं वयं वदामः, तेन अस्माकं कुत्र अज्ञानं वर्तते कुत्र ज्ञानं वर्तते एतस्य परिज्ञानं भवति। अतएव लिखितं वर्तते शास्त्रे एकस्तपो द्विधा विद्या। तपश्चर्या तत्र एकाकी सन् क्रियते। विद्याध्ययनस्य कृते तत्र विद्यार्थिद्वयं ब्रह्मचारिद्वयम् आवश्यकं भवति। कथमिति चेत् परस्परं स्वकीयम् अधीत विषयं श्रावयन्ति। तेन विषयस्य चारुता आगच्छति, विषये वैशिष्ट्यम् आगच्छति। अतएव लिखितं वर्तते एकस्तपो द्विधा विद्या। द्विधा नाम तत्र न्यूनातिन्यूनं द्वौ भवतः, त्रयः चत्वारः भवन्तु चेत् तदापि शोभनं भवति। त एवं तत्र स्वाध्यायकाले प्रवचनकालः। अपरं प्रवचनं भवति शिष्येभ्यः उपदेशः। तो शिष्येभ्यः उपदेशः चेत् क्रियते तर्हि कदाचित् शिष्याय अध्यापनेन ये विषयाः तत्र अध्ययन समये स्वाध्याय समये अधिकाः स्पष्टाः नैव जाताः, यदा भगवन्तः अध्यापनं कुर्वन्ति तदा गुरुत्वम् आगच्छति भवत्सु। तेन सरस्वती कृपया कदाचित् अस्पष्टाः अपि विषयाः स्पष्टाः भवन्ति। ग्रन्थानाम् अवलोकने काचित् अपरा न्यूना
बुद्धि उपजायते प्रतिभाख्या तेन विषयः स्पष्टः भवति। अतः विद्यायाः प्रवचनकालेनापि उपयोगिता। प्रथमा उपयोगिता भवति विषय संशोधनस्य विषयगत अशुद्धेः परिज्ञानाय स्वकीय सहपाठिना सह अथवा सहपाठिभिः सह तस्य प्रवचनम् अनन्तरं विषयस्य संशोधनम् अनन्तरं तत्र छात्रेभ्यः अध्यापनं। तेन छात्राः यदा किमपि नूतनं प्रश्नं कुर्वन्ति तदापि विषयस्य संशोधनं भवति। अयं कश्चन क्रमः पारम्परिकः अधुनापि विद्यते पारम्परिकेषु गुरुषु अध्यापकेषु च। एकमेव तत्र व्यवहारकाले इत्युक्तं भवति। व्यवहारोऽपि द्विविधः। शास्त्रीयः यः विचारः स कदाचित् तस्य विषयस्य ये मुख्याः उपायाः जीवनदर्शने आवश्यकाः तेषां तत्र उपायानां संयोजनं तस्य सम्यक्तया तत्तदाचाराणां परिपालनं। यदा सत्यं वदेत् नानृतं स्वाध्यायोऽध्येतव्यः एवं रूपेण यानि यानि तत्र नियमानि कथितानि सन्ति, तत्र नियमाः विशेषाः कथिताः सन्ति, तत्र तावत् जीवने तेषां तादृशः उपयोगः भवतु नाम। अन्यथा इत्थमेव स्यात् यथा कश्चन अतीव सुस्वादु भोजनं निर्वाति तस्य गन्धमपि गृह्णाति किन्तु तस्य भोक्तुम् अधिकारः न वर्तते, तर्हि तस्य स्वादु नैव जानाति। कीदृशं स्वादु भवति एतस्य निर्मितस्य अन्नस्य व्यञ्जनानां वा। एवमेव तत्र बहूनि शास्त्राणि अधीतानि अध्यापितानि किन्तु शास्त्रेषु ये जीवनोन्नायकाः नियमाः सन्ति तेषां परिपालनं न विहितं चेत् तर्हि व्यर्थं जीवनं भवति। अपि च अपरः तत्र व्यवहारः भवति यागकर्मणि तेषां विधानं। याग नाम देवपूजा संगतिकरण यज्ञदानं। तत्र देवपूजा विषये आराधना विषये तेषां तत्र अधीतशास्त्राणाम् उपयोगः भवतु। तत्र सज्जनानां समीपे वार्ताकरणे विदुषां तत्र समाजे संगोष्ठ्यां वा तेषां तत्र विचारः यः भवति तत्र तस्य उपयोगः भवतु नाम संगतिकरण यज्ञकर्म यथा दर्शपूर्णमासयागः एवमेव तत्र अन्ये यागाः ये सन्ति ये ब्राह्मणैः क्रियन्ते, ब्राह्मणः एव यजमानः भवति, ब्राह्मणः एव याजकः भवति, अथवा तत्र ये यागाः वाजपेयप्रभृतयः यत्र यजमानत्वेन राजन्याः भवन्ति, क्षत्रियाः भवन्ति, एवं भूतानां यागानां तत्रापि सत्रादीनाम् आयोजनं भवति। अतएव यागकर्मणि एतानि चत्वारि कर्माणि भवन्त्येव। तत्र देवपूजापि भवति, संगतिकरणं तत्र उपदेशादिकं भवति, यज्ञकर्म तु भवत्येव, दानमपि भवति। एतानि सर्वाणि कर्माणि यागे भवन्ति इति कृत्वा यज्ञं वै श्रेष्ठतमं कर्म इति तत्र श्रौतग्रन्थेषु नाम तत्र ब्राह्मणग्रन्थे संहिताग्रन्थे एवं सर्वं प्रतिपादितं वर्तते। तो इत्थम् एते चत्वारः उपायाः तत्र विद्यायाः भवन्ति। अतएव चतुर्भिः प्रकारेण विद्या उपयुक्ता भवति इति भाष्यकारेण प्रतिपादितं। तस्मात् अनभिप्राय शब्दानां प्रतिपत्तौ प्रतिपाठः इत्यादि विचारितम् आसीत्। एवं सर्वं जातम्। अधुना प्रश्नः भवति प्रतिपत्तिपाठः नैव करणीयः, तत्र न वयं कर्तुं शक्यते।
तर्हि कः एवं भूता उपायः येन इमे सर्वे शब्दाः प्रतिपत्तव्याः स्युः इति विचार्य प्रश्नः क्रियते आचार्यैः। कथं तर्हि इमे शब्दाः प्रतिपत्तव्याः, अर्थात शब्दानां प्रतिपादनं शब्दानां परिज्ञानं कया रीत्या भवेत् इति प्रश्नः भवति। भगवान् भाष्यकारः समादधाति किंचित सामान्य विशेषवल्लक्षण प्रवर्त्यम्। यतो हि जगति यादृशः व्यवहारः चलति यया रीत्या एतत् सर्वं जगत् प्रवर्तते तद् रीत्यैव अन्यान्यपि कार्याणि कर्तव्यानि भवन्ति। कथं? प्रायः वेदे नियमद्वयं प्रतिपादितम्। एकः सामान्यः नियमः, यः नियमः सर्वैः पालनीयः भवति। अतएव तत्र मनुस्मृतौ लिखितं धर्मोऽयं सार्ववर्णिकः। अयं धर्मः सार्ववर्णिकः, सत्यं वद धर्मं चर इत्येवं रूपेण तत्र दान दयालुता प्रभृतयः धर्माः ये सन्ति ते सार्ववर्णिकाः धर्माः भवन्ति। त एव मानवधर्माः। तेषां धर्माणां पालनेनैव मानवः मानवः भवति इति कृत्वा केचन विशिष्टनियमाः, एते नियमाः ब्राह्मणैः पालनीयाः, एते नियमाः क्षत्रियैः पालनीयाः, एते नियमाः वैश्यैः पालनीयाः, एते नियमाः शूद्रैः पालनीयाः। एवं भूताः ये नियमाः ते विशेष नियमाः सन्ति। तो ये विशेष नियमाः ते यस्य कृते ते नियमाः कथिताः सन्ति त एव तान् नियमान् पालयन्ति, अन्ये च तान् न पश्यन्ति। एवमेव शास्त्रेऽपि भवतु न, शास्त्रेऽपि सामान्य नियमाः भवन्तु, विशेष नियमाश्च भवन्तु। अतएव आचार्यैः कथितं किंचित सामान्य विशेषवल्लक्षणं प्रवर्त्यम्। कारणं किमर्थते? यादृशं स्वरूपं जगति प्रतिष्ठितं सत् जगत् समुन्नतिं लभते तादृशं नियमम् अंगीकृत्य शास्त्रमपि समुन्नतिं प्राप्नुयात् इति निश्चयं ज्ञात्वैव भाष्यकारेण एतत् कथितं किंचित सामान्य विशेषवल्लक्षण प्रवर्त्यम्। अतएव कथयन्ति अग्रे येन अल्पेन यत्नेन महतो महतः शब्दौघान् प्रतिपद्येरन्। अल्पेन यत्नेन, सामान्य नियमः विशेष नियमः। तो ये सामान्य एवं भूताः शब्दाः येषां तत्र प्रतिपत्तिः, येषां ज्ञानं, येषां व्युत्पत्ति परिज्ञानं सामान्य नियमैः भवति, तेषां व्युत्पत्तिः तैरेव स्युः। एवं भूताः शब्दाः येषां सामान्य नियमेन व्युत्पत्ति ज्ञानं न भवितुमर्हति, तेषां कृते तत्र केचन विशिष्टाः नियमाः भवन्ति। यतो हि विशिष्टाः नियमाः येषां कृते भवन्ति त एव न्यूना एव सन्ति। अतएव भाष्यकार सूत्रकारेण केवलम् एकं प्रयोगं साधयितुमपि सूत्रं विहितम्। यथा वाचोऽग्मिन्, तो वाग्मी इति सिद्धये केवलम् एकमेव सूत्रम्। एवं भूतम् अपि अनेकानि सूत्राणि सन्ति। एवं तत्र सूत्राणि तथा भूतानि कथितानि सन्ति। पुनः प्रश्नः भवति तादृश सामान्य विशेष स्वरूपं किं कीदृशं भवेत्, किं पुनस्तत्? तदा आचार्याः कथयन्ति उत्सर्गापवादौ, उत्सर्गरूपः नियमः, अपवादरूपः नियमः।
कश्चित् उत्सर्गः कर्तव्यः, कश्चित् अपवादः कर्तव्यः। उत्सृज्यते सामान्येन प्राप्यते यह असौ उत्सर्गः। अर्थात यह सामान्येन सर्वं कार्यं करोति एवं भूतः नियमः उत्सर्गः कथ्यते। अपवादः अपोद्यते इति अपवादः। अपोद्यते नाम तत्र विशिष्टं गृह्यते, विशिष्ट को विशिष्टं गृह्णाति, अतएव अत्र सः अपवादः भवति। तो कश्चित् उत्सर्गः कर्तव्यः, कश्चित् अपवादः करणीयः। तर्हि व्याकरणशास्त्र कथं तत्र उत्सर्गापवादयोः स्वरूपं कीदृशं स्यात्, कथं जातीयकः पुनः उत्सर्गः कर्तव्यः, कथं जातीयकः अपवादः। अत्र जातीय प्रत्ययः केन प्रकारेण इति कथं जातीयकः, कथं जायते अर्थात केन प्रकारेण, कया रीत्या, तत्र उत्सर्गशास्त्रं करणीयं भवति। कथं जातीयकः अर्थात कया रीत्या, तत्र अपवादः करणीयः भवति। तर्हि भगवान् भाष्यकारः उत्तरति सामान्येन उत्सर्गः कर्तव्यः तद् यथा कर्मण्यः तद् विशेषेण अपवादः तद् यथा आतोनुत्सर्गे कः। उदाहरणत्वेन वदति यत्र सामान्य शास्त्रम् उत्सर्गशास्त्रम्, यथा पूर्वं अस्माभिः प्रतिपादितम्, एवं भूताः शब्दाः ये सामान्य नियमैः एव व्युत्पाद्यन्ते तेषां कृते सामान्य नियमः अर्थात् उत्सर्ग नियमः भवति। येषां च प्रतिपादनं सामान्य नियमैः संभवं नास्ति, एवं भूताः शब्दाः अल्पाः एव भवन्ति इति कृत्वा तेषां कृते तत्र विशेषेण सः नियमः करणीयः, स एव अपवादः यथा आतोनुत्सर्गे कः। तो कर्मण्यण् इति सूत्रं ये धातवः सन्ति तेषां कर्मणि उपपदे तेभ्यः सर्वेभ्यो धातुभ्यः अण् प्रत्ययः भवति। किन्तु एवं भूताः धातवः ये आकारान्तः सन्ति, दीर्घाकारान्तः सन्ति, उत्सर्गरहिताश्च वर्तन्ते, तेभ्यः कर्मणि उपपदे यः प्राप्तः अण् प्रत्ययः तं प्रबाध्य आतोनुत्सर्गे कः इति सूत्रेण तत्र क प्रत्ययः विधीयते, यथा गोदः कम्बलदः इत्यादिषु। तो इत्थं सामान्येन उत्सर्गः कर्तव्यः, विशेषेण अपवादः कर्तव्यः। तत्र उदाहरणमपि दत्तं यथा कर्मण्यण् यथा तो उत्सर्गे कः। तो इत्थं व्याकरणशास्त्रस्य विधान नियमं प्रदर्शितवान् आचार्य पतंजलिः। एवं रूपेण शास्त्र प्रणयनस्य या व्यवस्था पाणिनिना समाश्रिता सा कीदृशी इति बोधयितुम् अयं विचारः भगवता पतंजलिना अत्र उपपादितः। अत्र पुनः कश्चन एकः प्रश्नः उदेति, विषयोऽपि भिन्नः भवति। प्रायः वयं यदा कमपि शब्दम् उच्चारयामः तस्य ज्ञानं कुर्मः तर्हि तेन शब्देन पञ्च अर्थाः स्फुटिताः भवन्ति। केचते तत्र अनुगत जातिः, व्यक्तिः, लिंगम, संख्या, कारकम्
एतेव पंच प्रातिपदिकार्थाः प्रतिपादिताः सन्ति भूषण ग्रंथे मंजूषा ग्रंथे। एवमेव तत्र वाक्यपदीयेऽपि तेषां गणनात्यादेशरूपेण भिन्न भिन्न प्रकारेण विचार विषय संजाता वर्तते। स एव पदार्थ पदार्थत्वेन तेषां तत्र जात्यादीनां ग्रहणं भवति। अत्रापि स एव प्रश्नः अत्र उपस्थापितः, किं पुनराकृतिः पदार्थः आहोषित द्रव्यम्। यद्यपि एते पंच नामार्थाः प्रातिपदिकार्थाः कथिताः सन्ति, येषां विषये अस्माभिः उपादितं, किन्तु वस्तुतः द्वौ एव अर्थौ तस्य तत्र अव्यभिचरितौ अथ च विशिष्टतया प्रतीयते। कौचतौ जातिः व्यक्तिश्च। तत्र जातिः अतएव नागेशभट्टेन प्रवृत्तिनिमित्तं तदाश्रयः प्रातिपदिकार्थः इति तत्र प्रतिपादितं। प्रातिपदिकार्थ इति सूत्रे प्रवृत्तिनिमित्तं नाम जातिः, तदाश्रयानां व्यक्तिः। एतस्य सम्यक् व्याख्यानं तत्र विहिते। तत्र भूयान् कश्चन विचारः तत्र प्रवृत्तः वर्तते। अधुना ताम एव विशिष्टां व्यवस्थां स्वीकरोति। किं पुनः आकृतिः पदार्थः आहोषित द्रव्यम्। भाष्यकारः कथयति उभयम् इत्याह, अर्थात पदार्थत्वेन अस्माभिः जातिरपि स्वीक्रियते, पदार्थत्वेन अस्माभिः व्यक्तिः अपि स्वीक्रियते। सामान्येन ये दार्शनिकाः सन्ति तेषु केचन जातिवादिनः सन्ति, केचन व्यक्तिवादिनः सन्ति, केचन जाति विशिष्ट व्यक्तिवादिनः सन्ति इति। तत्र जाति विशिष्ट व्यक्तिवादिनः इति नियमत्रयं प्रसिद्धं वर्तते दार्शनिकेषु। भगवान् भाष्यकाराः अत्र वदन्ति यत् उभयथा उभयमित्याह कथं ज्ञायते। उभयथा हि आचार्येण सूत्राणि पठितानि, अर्थात यानि सूत्राणि आचार्यैः पठितानि सन्ति तेषु केचन जातिं पदार्थं मत्वा पठितानि, केचन व्यक्तिं पदार्थं मत्वा पठितानि सन्ति। तो यदा जातिं पदार्थं मत्वा पठितानि तदा जातिः पदार्थः, चेत् व्यक्तिं पदार्थं मत्वा पठितानि तानि व्यक्तिः पदार्थः। तो एवमेव बोधयति आचार्यः पतञ्जलिः यत् जातिरपि पदार्थः व्यक्तिरपि पदार्थः। तत्र जाति शब्दः अत्र आकृति शब्देन कथितः। उभयथा हि आचार्येण सूत्राणि पठितानि आकृतिं पदार्थं मत्वा जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्यां द्रव्यं पदार्थं मत्वा स्वरूपाणामेषेष एक विभक्तौ इति एक शेषम् आरभ्यते। प्रश्नोऽपि तत्र तादृशः कृतः वर्तते। किं पुनः आकृति पदार्थ आहोषित द्रव्यम्। आकृति शब्दः जातिबोधकः अत्र वर्तते। द्रव्य शब्दः तत्र व्यक्तिबोधकः वर्तते। तो जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् अत्र जात्याख्यायाम् इति लिखितं वर्तते। जातिः आख्यायस्य या जातेराख्या इति जातिराख्या जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम्। तथा जात्याख्ये शब्दे यत्र एकत्वस्य विवक्षा भवति तदा एकत्व विषयेपि बहुवचनस्य
तत्र प्रयोगः कर्तुं शक्यते रूपेण तत्र तादृशं कश्चन विशेषविचारः तत्र विहितः वर्तते। द्रव्यं पदार्थं मत्वा स्वरूपाणाम् इति। द्रव्यं नाम व्यक्तिं यतो जातेरेक शेषा न भवति, जाते एकत्वात् विभक्तो यानि स्वरूपाणि एव दृष्टानि तेषाम् एकः शिष्यते इति तत्र अर्थः तस्य प्रतिपादितः वर्तते। स्वरूपाणि इति कृत्वा स्वरूपाणां तत्र विभिन्नत्वस्य सत्त्वात् न हि जाति पदार्थे तेषां ग्रहणं भवितुमर्हेत्, जातेः रेकत्वात् अस्मात् हेतोः जातिरपि पदार्थः व्यक्तिरपि पदार्थः। यदा व्यक्ति पदार्थः भवति तर्हि समानस्वरूपाः अनेकाः व्यक्तयः भवन्ति, तेषु एकः एव शिष्यते, अन्ये लुप्यन्ते, किञ्चित् तात्पर्यं तस्य भवति। तो एतत् ज्ञानं विना तत्र जातिं व्यक्तिं वा पदार्थ स्वीकारे तादृशं ज्ञानं भवितुमर्हति इति सम्यक्तया प्रतिपादितम्। नागेशभट्टः अपि प्रदीपकारः एतस्य विषये सम्यक्तया प्रतिपादयति। सकल शास्त्र व्यवस्था एकतरपक्षाश्रयेण न सिद्ध्यति, अर्थात केवलं जाति पदार्थ स्वीकारे अथवा व्यक्ति पक्ष स्वीकारे सकल शास्त्र व्यवस्था पाणिनेः न संभवा भवति। अतएव प्रश्नपूर्वकं तस्य समाधानं विदधाति। किम आकृतिः किम पुनराकृतिः पदार्थ आवश्यकत्वेन रूपेण आकृति पक्षे केवल आश्रीमाणे सगृहीतौ विप्रतिषेधे इति नोपपद्यते। अत्र यदा केवलं जाति पक्षः श्रीयते तर्हि सकृतो विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति परिभाषायाः उपपत्तिः न स्यात्। केवलेपि व्यक्तिपक्षे पुनः प्रसंग विज्ञान इत्यादि न पठेत, अर्थात एतस्याः परिभाषा तत्र आवश्यकता न स्यात्, शून्यता स्यात्। अस्माद् हेतोः उभौ पक्षौ स्वीकरणीयो भवतः इति एकं मतम्। अग्रे तत्र तस्मात् लक्ष्य सिद्धे क्वचित् प्रदेशे कश्चित् पक्षः परिगृह्यते, अर्थात लक्ष्य सिद्धे क्वचित् जाति पक्षः क्वचित् व्यक्ति पक्षः स्वीक्रियते, उभौ अपि पक्षौ सम्मान्यौ भवतः। अत्र जातिवादिनः के भवन्ति, विशेषेण तत्र मीमांसकाः जातिवादिनः। अत्र जातिरेव शब्देन प्रतिपाद्यते, शब्देन तत्र जातेरेव प्रतिपादनं भवति। कथं व्यक्तीनाम् आनन्त्यात् संबंध ग्रहण असंभवात्। यदि अनेके व्यक्तयः प्रत्युच्चारणे शब्दो विद्यते इति रीत्या तत्र प्रत्येकं शब्दानाम् उच्चारणे अपि तत्र अनेके सन्ति। तेषां व्यक्तीनाम् आनन्त्यात् तेषां तथा अनुगमः न भवितुमर्हति। अतः संबंध ग्रहणं न संभवति। अतः जातिः स्वीक्रियते, जातिरुरेकैव, तो तेन शब्दार्थयो सम्बन्धः प्रभवति। सा च जातिः सर्वव्यक्तिषु एकाकार प्रत्ययदर्शनात् अस्ति इत्यवसियते। तस्याः जातेः कथं ज्ञानं भवति, तो सर्वव्यक्तिषु एकाकार प्रत्ययदर्शनात्। यथा एकः घटः केनचित् दृश्यते, 10 वा घटाः केनचित् दृश्यन्ते, 100 घटाः केनचित् दृश्यन्ते। तो प्रत्येकं घट व्यक्तीनां यत् स्वरूपं वर्तते तत्स्वरूपं समानमेव वर्तते, तुल्यमेव वर्तते। अतएव तत्र घटत्व जाति स्वीक्रियते।
अतः एकम घट व्यक्ति दृष्ट्वा तत्र स्मृता या जाति सा सर्वेषां घटानां बोधिका भवति। अतएव अत्र लिखितं सा च जातिः सर्वव्यक्तिषु एकाकार प्रत्यय दर्शन। तो सा च जातिः सर्वव्यक्तिषु ये अखिलाः घटवृत्तयः सन्ति तासु एकाकार प्रत्यय दर्शनात् अस्ति सा जाति इति गम्यते इति प्रतीयते। तस्यां प्रतीतायां तदावेशात् तदवच्छिन्नं द्रव्यं प्रतीयते। तो सा जाति सर्वव्यक्तिषु एकाकार प्रत्यय दर्शनात्। तो सर्वेषु द्रव्येषु व्यक्तिषु एकाकार प्रत्यय दर्शनात् सा जाति कथं गृह्यते तत्र अस्तीति अवसीयते। सा जाति अस्ति इति तादृशः निश्चयः कश्चन भवति। तत्र गवादयः शब्दाः भिन्न द्रव्य समवेतां जातिम् अवदति। सा च तत्र गव्यादयः या गवादयः शब्दाः भिन्न द्रव्य समवेताम् अर्थात तत्र भिन्न द्रव्य समवेत अर्थात भिन्न भिन्न द्रव्य समवेता समवाय संबंधेन विद्यमाना या जाति। संवेतत्वं नाम समवाय संबंधेन विद्यमानत्वं। संवेतत्वं नाम समवाय संबंधे विद्यमानत्वं। तो समवाय संबंधेन विद्यमानता भवति। केषां विद्यमानता भवति समवाय संबंधेन? जातीनां जातिः या भवति सा स्वकीये आश्रये भासते। तत्र गवादयः शब्दाः भिन्न द्रव्य संवेतां जातिम् अवदति। भिन्न द्रव्य संवेतां भिन्नाः ये द्रव्याः तत्र समवायतेन वर्तमानाः ये तत्त्वविशेषाः। तो तान् तत्त्वविशेषान् तत्र अस्ति तत्र तान् पश्यति। अतएव सर्वव्यक्तिषु एकाकार प्रत्यय दर्शनात् सह जातिः अस्ति इति ज्ञायते। तत्र गवादयः शब्दाः भिन्न द्रव्य से जातिम् अविदति। गवादयः शब्द यथा गो शब्दे तत्र गवादयः शब्दाः गौः धेनुः एवं भूताः शब्दाः भिन्न द्रव्य संवेतां भिन्न द्रव्ये समवाय संबंधेन विद्यमाना या जातिः तां कथयन्ति। एतदर्थमेव अत्र ज्ञानं जायते। तो तस्यां प्रतीतायां तदावेशात् तदवच्छिन्नं द्रव्यं प्रतीयते। अर्थात तस्यां जात्यां प्रतीयमानाः प्रतीयतायां ये जात्यां तस्यां जात्यां प्रतीतायां तदावेशात् अर्थात जात्यावेशात् तदवच्छिन्नं जात्यवच्छिन्नं यद्द्रव्यं तद्द्रव्यं प्रतीयते। यथा शुक्लादयः शब्दाः गुण संवेतां जातिम् आचक्षते। यथा शुक्लादयः शब्दाः केनचित् उच्चार्यते। अनन्तरं तत्र ये तत्र विशेषवाचिनः सन्ति शब्दाः तेषामपि उच्चारणं क्रियते। तो तत्र यत् तेषां शब्दानां या काचन जातिः स तत्र कथनीया भवति। तो एते शुक्लादयः गुणे तु तत्सम्बन्धात् प्रत्ययः गुणे तर्हि जाति संबंधात् प्रत्ययः भवति। द्रव्ये संबंधि संबंधात् यतो हि द्रव्ये संबंधः भवति गुणानाम् और तत्रापि जातिः वर्तते। अतः अत्र द्रव्य संबंधित्वं भवति इति एवं रूपेण प्रतिपादयन्ति जाति विषये। अपि च संज्ञा शब्दानाम् अपि अद्व्युत्पत्ति प्रवृत्त्या विनाशात् पिंडस्य कौमार यौवनाद्यवस्था भेदेपि स एवं इत्यभिन्न प्रत्यय निमित्ता डित्थादिका जातिर्वाच्या। एतत् कैयटं प्रतिपादयति संज्ञा शब्दाः ये सन्ति उत्पत्ति प्रवृत्त्या विनाशात् पिंडस्य यथा भवन्तः
या केचन जन्म गृह्णाति अनन्तरं शनैः वर्धते पूर्वं शिशुरूपम् अनन्तरं कुमाररूपम् अनन्तरं यौवनावस्था अनन्तरं तत्र वृद्धावस्था एवं रूपेण अवस्थाभेदाः भवन्ति। तत्रापि अयं जनः इत्याकारिका यः प्रतीतिः भवति सा प्रतीतिः तत्र भवति। एवं तत्र जातेः यतो हि शरीरं शीर्यते जीर्यते यत् तत् शरीरम् इति व्युत्पत्त्या प्रतिदिनं शरीरं भिन्नं भिन्नं भवति, किन्तु तत्र प्रतिदिनं व्यवहारः तत्र भिन्नः न भवति। स एव व्यवहारः, स एव अयं जनः इत्याकारिका प्रतीतिः काचन भवति। अतएव सा जाति कथ्यते। एवं क्रियासु अपि तादृशी जाति स्वीक्रियत एव इति तत्र प्रतिपादितम्। अतएव पठित पठितापित्नि तत्रापि अवन्य रूपेण भाषमाना यः पठ धातुः तत्र तत्तेन रूपेण तथा गृह्यते। किन्तु इत्थं भवति अयं विचारः मीमांसकानां विशेषतः ये केवलं जाति पदार्थवाचिनः सन्ति। भाष्यकाराः कथयन्ति ये सर्वे वैयाकरणाः व्यक्तिवादिनः सन्ति, जातिवादिनः अपि सन्ति। शब्दस्य व्यक्तिरूपाभिधेया एवं अर्थात जातौ शक्ति स्वीकरणीय किंतु व्यक्तौ अपि शक्ति स्वीकरणीय, अन्यथा बहूनि कार्याणि न सिद्धानि इति कृत्वा तेषां जातिपक्षे जातिपक्षः अपि तेषां विषये अर्थात तत्र एतेषां व्यक्तीनामपि व्यक्तिषु अपि तत्र अर्थः पदार्थत्वं स्वीकरणीयमेव। एवं रूपेण अत्र सम्यक्तया प्रतिपादनं संजातम्। अग्रे पुनः प्रश्नः भवति, शब्दाः नित्याः वा सन्ति अनित्याः वा सन्ति? यतो हि द्विविधाः शब्दाः प्रसिद्धाः वर्तन्ते। अग्रेपि चत्वारि संज्ञा त्रयोस्य पादौ त्रयोस्य पादाः इति विषये प्रतिपादितं। तत्रैव सम्यक्तया तत्र कथितं वर्तते यत् द्वे शीर्षे सप्तहस्तासु द्वे शीर्षे, तर्हि द्वे शीर्षे शब्दात्मानो नित्याः कार्यश्च इति भाष्यकारेण प्रतिपादितं। तत् स एव अत्र प्रश्नोऽपि समागतः यत् शब्दः नित्यो वा भवति, शब्दः कार्यो वा भवति। कार्यो नाम क्रियते असौ कार्यः अर्थात नित्यः अनित्यः, कार्याणाम् अनित्यः। यतो हि कार्यं नित्यं, यतो हि यः प्रारभते यश्च समाप्यते सः अनित्यः भवति। और यस्य आरम्भः कदा जातः, कम कालं यावत् एतस्य स्वरूपं तिष्ठति एतस्य ज्ञानं नास्ति चेत् सः पदार्थः नित्यः भवति। अतएव किं पुनर्नित्यः शब्दः आहुषित कार्यः इति प्रश्नः भवति। यतो हि एतत् शब्दशास्त्रम्, शब्दशास्त्रे शब्दः एव सर्वं भवति। अतएव शब्द विषये अत्र चर्चा समागता। किं पुनर्नित्यः शब्दः आहुषित कार्यः शब्दः नित्यः भवति अथवा कार्यः भवति। यतो हि वैयाकरणनये स्फोटात्मकः यः शब्दः सः नित्यः। एवमेव ये नैयायिकप्रभृतयः सन्ति तेषां मते ध्वनिः शब्दः, तेषां मते सः शब्दः अनित्यः भवति। एकः अपरोऽपि पक्षः वर्तते। कः पक्षः सः? यत् शब्दः यः नित्यः शब्दः स्फोटात्मकः, यः अनित्यः शब्दः ध्वनिरूपः। तो नित्यः शब्दः स्फोटात्मकः व्यङ्ग्यः, अथ च यः शब्दः ध्वनिरूपः सः व्यञ्जकः शब्दः। अतः शब्दस्य स्वरूपद्वयमपि प्रसिद्धं व्याकरणशास्त्रेऽपि
किन्तु सामान्यतया शब्द विषये कीदृशं स्वरूपं वर्तते, शब्दाः नित्याः वा सन्ति अथवा कार्याः सन्ति, अपि च कथम् एवं भूतः प्रश्नः समागतः इत्यस्मिन् विषये अस्माभिः विचारः करणीयः। तत्र भाष्यकाराः कथयन्ति यत् संग्रहे एतत् प्राधान्येन परीक्षितं नित्यो वा स्यात् कार्यो वा। संग्रह ग्रन्थे एतस्य भूयान् प्रयासः तत्र कृतः वर्तते, यत् शब्दः नित्यः भवति अथवा शब्दः अनित्यः अर्थात् कार्यः भवति, एवं रूपेण कश्चन तत्र विचारः वर्तते। तत्र दोषाः, तत्र उक्ताः दोषाः, तत्र दोषाः अपि उक्ताः चेत् शब्दः नित्यः स्वीक्रियते तर्हि के दोषाः भवन्ति। अपि च शब्दः तत्र अनित्यश्चेत् तत्र के गुणाः के दोषाः सन्ति। अतएव अत्र उक्तं तत्र दोषाः प्रयोजनानि अपि उक्तानि। अनन्तरं तत्र निर्णयः कश्चन कृतः वर्तते। तत्र तु एष निर्णयः यद्येव नित्यः अथा विकार्यः उभयथापि श्रवणं लक्षणं प्रवर्त्यम्। अर्थात शब्दः नित्यो वा भवतु, शब्दः अनित्यो वा भवतु, किन्तु एतेषां तत्र यल्लक्षणं तत्करणीयमेव, एतस्य विचारः तादृशः करणीयः एव इत्येवम् अत्र विचारः भगवता भाष्यकारेण कृतः। यतो हि अन्यत् यत् प्रकरणं वर्तते तस्य विषये तस्य विवेचनं सम्यक्तया करणीयं भवेत्, तस्य कृते कालः अपेक्षते। अतः अद्य अत्रैव अस्माभिः विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।